अभिवादये, अहमस्मि गवीशः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। ब्रिक्स देशैः कृतं पहलगामातङ्क्याक्रमणस्य निन्दनं। घोषणापत्रे आतङ्कवादस्य सर्वाणि रूपाणि विरुध्य योद्धुं ख्यापिता प्रतिबद्धता। आतङ्कवादविषये उभयथा व्यवहारः नैव भवेत् पुरस्कृतः। प्रधानमंत्री नरेंद्र मोदी वैश्विक शांतिं सुरक्षां च परस्परं हितेभ्यः भविष्यार्थं च आधारभूतां कथितवान्। असौ उक्तवान् नैजस्वार्थ्याय राजनीतिकस्वार्थ्याय वा आतङ्कवादस्य आतङ्किनां वा नैव स्यात् समर्थनम्। आतङ्कवादस्य निन्दनं भवेत् अस्मदीयः सिद्धान्तः। रक्षामंत्री राजनाथ सिंहः अद्य रक्षालेखाविभागस्य ऐषमः नियन्त्रकसम्मेलनम् उद्घाटयेत्। नवदिल्ल्यां 3 दिनानि यावत् प्रवर्तेत सम्मेलनम्। गाजा संघर्षविरामे इस्राएल हमास समूहयोः मिथः कतरदेशे वार्ता प्रवर्तमाना। नेतन्याहु इत्यसौ अद्य वाशिंग्टन इत्यत्र ट्रम्प इत्यनेन सम्मिलेत्। बर्मिंघम इत्यत्र भारतीय क्रिकेट दलस्य 58 वर्षाणामनन्तरं प्रथमः जयः। इंग्लैंड दलं 33 धावनाङ्कैः पराभूतम्। पञ्चस्पर्धात्मिका शृङ्खला 1-1 इत्यङ्कान्तरालेन साम्यं भजते। लॉर्ड्स इत्यत्र जुलै मासस्य 10 दिनाङ्कात् भवेत् तृतीया निकषस्पर्धा। सम्प्रति वार्ताः विस्तरेण। रियो डी जेनेरो इत्यत्र आयोज्यमाने 17 ब्रिक्स शिखर सम्मेलने सदस्यदेशानां नेतारः सहभागितां कुर्वन्तः सन्ति। ब्रिक्स समूहे सदस्यत्वेन 11 देशाः सन्ति। ब्राजील देशः ऐषमः ब्रिक्स शिखर सम्मेलनस्य अध्यक्षतां कुर्वन्नस्ति। मुख्यतया ऐषमः केन्द्रभूताः शान्ति सुरक्षा वैश्विक सुशासनगतादि विषयाः सन्ति। तत्रैव ब्राजील देशस्य राष्ट्रपतिः उपोद्घाते आतङ्कवादस्य विशेषरूपेण पहलगामातङ्क्याक्रमणस्य निन्दनम् अकरोत्। असौ उक्तवान् द्वेषार्थं कुत्रापि स्थानं नैव भवेत्। सहैवासौ संयुक्तराष्ट्रसङ्घं समेत्य अन्यासु वैश्विकसंस्थासु अपि परिष्कृतेः विषयम् उपस्थापितवान्। प्रधानमंत्री नरेंद्र मोदी रियो डी जेनेरो इत्यत्र स्थिते म्यूजियम ऑफ मॉडर्न आर्ट इत्यत्र सम्प्राप्नोत्। ब्राजील देशस्य राष्ट्रपतिः लुईज इनासियो लूला दा सिल्वा इत्यसौ प्रधानमन्त्रिणः स्वागतं विहितवान्। ब्रिक्स समूहस्य स्थापना षडधिक-2000 वर्षे जाता। ब्राजील, रशिया, भारत, दक्षिणाफ्रीका, चीन इत्येते देशाः ब्रिक्स वर्ति संघटनस्य संस्थापकसदस्याः सन्ति। 10-2000 वर्षे दक्षिणाफ्रीका एतस्मिन् संघटने युक्तः अभवत्। 24-2000 च वर्षे मिस्र, इथियोपिया, ईरान, संयुक्तारबामीरात, सऊदी अरब, इंडोनेशिया इत्येते 6 नूतनाः सदस्यदेशाः सम्मिलिताः। अधुना च ब्रिक्स समूहे आहत्य 11 सदस्यदेशाः सन्ति, अथ 12 सहयोगिदेशाः सन्ति इति। प्रधानमंत्री नरेंद्र मोदी रियो डी जेनेरो इत्यत्र मलेशिया देशस्य प्रधानमन्त्रिणम् अनवर इब्राहिम इत्येतं मिलितवान्। उभयोः नेत्रोः मिथः तत्र प्रमुखेषु द्विपक्षीयप्रकरणेषु चर्चा जाता। तत्रैव प्रधानमंत्री नरेंद्र मोदी क्यूबा देशस्य राष्ट्रपतिं मिगेल दियास कानेल इत्येतं मिलितवान्। रियो डी जेनेरो इत्यत्र जाते उपवेशने उभाभ्यां नेतृभ्यां विविधाः द्विपक्षीय विषयाः चर्चिताः। रक्षामंत्री राजनाथ सिंहः अद्य रक्षालेखा विभागस्य ऐषमः नियन्त्रकसम्मेलनं समुद्घाटयेत्। नवदिल्ल्यां तावत् 3 दिनानि यावत् इदं सम्मेलनं प्रवर्तेत। सम्मेलने एतस्मिन् रक्षालेखाविभागस्य प्राशासनिकसेवायाः शिक्षाविदः च सम्मिलिताः भविष्यन्ति। केन्द्रीय सहकारिता मंत्रालयस्य 4-वर्षसम्पूर्त्यवसरे केन्द्रीय सहकारिता गृहमंत्री अमित शाहः गुजरात राज्यस्य आणन्दस्थिते अमूल दुग्धोत्पादनस्थले आयोजिते कार्यक्रमे सहकारिता जगतः सम्बद्धजनान् समबोधयत्।
आयोजितस्य अस्य कार्यक्रमस्य मुख्य शीर्षकः सहकारिता से समृद्धि इति आसीत्। कार्यक्रमावधौ अमितशाहः अवदत् यत् दुग्धोत्पादनक्षेत्रात् बैंकिंग क्षेत्रं यावत् प्रत्येकस्मिन् क्षेत्रे अद्य सहकारी समितयः पूर्णक्षमतया सह देशस्य आर्थिक विकासाय योगदानं प्रददति इति। दूध से लेकर बैंकिंग तक, चीनी मिलों से लेकर मार्केटिंग तक और कैश क्रेडिट से लेकर डिजिटल पेमेंट तक आज सहकारी समितियां सक्षमता के साथ देश के आर्थिक विकास में योगदान दे रही है। अमूल की भूमि पर खड़ा रहकर मैं बोल रहा हूं, 36 लाख बहनें गुजरात में और 20 लाख बहनें देश में हर रोज परिश्रम कर कर दूध भरती है। 80,000 करोड़ का टर्नओवर है। अगले साल की बैलेंस शीट 1 लाख करोड़ की आएगी और इसका मुनाफा मेरी ये 56 लाख बहनों के अकाउंट में जाता है। केंद्रीय स्वास्थ्य मंत्री जेपी नड्डा दिल्ल्याः च मुख्यमंत्रिपदासीना रेखा गुप्ता विज्ञान भवने समायोजिते कार्यक्रमे आयुष्मान भारत पंजीकरण वाहनाय हरितध्वजं प्रदर्शितवन्तौ। अत्रावधौ केंद्रीय स्वास्थ्य मंत्री जेपी नड्डा उक्तवान् यत् प्रधानमंत्री आयुष्मान भारत स्वास्थ्य संरचनाभियानस्य अन्तर्गतं 21,200 अस्य वर्षस्य फेब्रुवरी मासं यावत् दिल्ली प्रदेशाय 1700 कोटि रूप्यकाणि प्रदत्तं गतानि, परञ्च साम्प्रतं यावत् प्रदत्तधनराशेः व्ययः नैव अभवत् इति। आयुष्मान भारत, प्रधानमंत्री आयुष्मान भारत हेल्थ इंफ्रास्ट्रक्चर मिशन, जो 2020-21 से प्रारंभ हुआ और जिसके अंत 2025 के अंत में हो जाएगा, 26 के मार्च में, उसमें हमने 1700 करोड़ रुपए दिए हुए थे। 1700 करोड़ 21 से लेकर के 20 फरवरी 2025 तक एक पैसा नहीं खर्च हुआ। और अब ये रेखा जी के कंधों पर बड़ी भारी जिम्मेवारी आई है कि उनको अब 8 महीने के अंदर ये 1700 करोड़ रुपए खर्च करके दिल्ली की जनता के लिए लगाना। राष्ट्रीय स्वयंसेवक संघस्य त्रिदिवसीयस्य अखिल भारतीय प्रांत प्रचारकोपवेशनस्य समापनं ह्यः दिल्ल्याः केशवकुञ्ज इत्याख्ये संघकार्यालये जातम्। ध्येयं यत् इदम् उपवेशनम् अस्य मासस्य 4 दिनाङ्कतः 6 दिनाङ्कपर्यन्तं समायोजितम्। उपवेशने संघप्रमुखस्य डॉ मोहन भागवतस्य अध्यक्षतायाम् अनेकेषु विषयेषु चर्चा संवृत्ता। पंजाब छत्तीसगढ़ राज्ययोः धर्मान्तरणकुचक्रविषये अथ अक्टोबर मासस्य 2 दिनाङ्के विजयादशम्याः शुभावसरे संघस्य 100-वर्षपूर्तिकार्यक्रमस्य आयोजने प्रमुखतया चर्चा जाता। नेपाल देशस्य काठमाण्डु नगरे अनतिचिरमेव विश्वसंस्कृतसम्मेलनं समायोजितं गतम्। एतस्मिन् च सम्मेलने देशविदेशेभ्यः समागताः विद्वांसः संस्कृतानुरागिणः च विभिन्नसत्रेषु सोत्साहं भागं गृहीतवन्तः। कविसमवायः अपि तावत् विश्वसंस्कृतसम्मेलने आयोजितः आसीत्, यत्र अनेके प्रतिष्ठिताः संस्कृतकवयः स्वरचनाः प्रस्तुतवन्तः। तेषु कविषु एव अन्यतमेन युवविदुषा सह संवादं विहितवान् अस्मदीयः वार्ताहरः डॉ नारायण दत्त मिश्रः। आधुनिकाः कवयः अपि अत्र विश्वसंस्कृतसम्मेलने तत्र स्वप्रतिभां प्रदर्शयन्तः तत्र आरक्षिताः। तेषु एव कश्चन विशिष्टः कविः शशिकान्त तिवारी नाम शशिधरः इत्याख्यः अत्र अस्मत्समक्षम् उपस्थितः। स्वागतमस्तु। जी, सादरं प्रणामाः। भवतामपि हार्दिकं स्वागतं। नमो नमः। ज्ञातुकामः यत् तत्र काव्यक्रमे कथं संस्कृतस्य प्रसारः भवितुमर्हति, एवं विधमेव तत्र प्रस्तुतीकरणं भवतः अत्र आसीत्। किम् एतस्य स्वारस्यम्? अत्रत्य वातावरणं दृष्ट्वा, अत्रत्य संस्कृतस्य प्रचारदृष्टिं दृष्ट्वा मम मनसि एका भावना आगता यत् यद्यपि अस्माभिः बहुविधकाव्यानि लिख्यन्ते, परन्तु अत्र कः सन्देशः अपेक्षितः? एतदुद्देश्यमधिकृत्य अस्य सम्मेलनस्य मुख्यम् उद्देश्यम् अस्ति सम्पूर्णेऽपि विश्वे संस्कृतस्य प्रचारः प्रसारः भवेत्, सम्पूर्णमानवाः संस्कृतं वदेयुः। एतत् कृत्वा कथं न एतत् विषयम् आलक्ष्यीकृत्यैव कविता निर्मेया
इति कृत्वा सद्यः रात्रौ एव मया कवितायाः निर्माणं कृतम्। अयि सखे संस्कृतमेव पठत्वं। तस्य गीतस्य विशिष्टता आसीत् गीतमासीत् तत् रागबद्धम्। अपि च संस्कृते व्याकरणपठनेन को लाभः, साहित्यपठनेन को लाभः, दर्शनपठनेन को लाभः, आगमनिगमपठनेन को लाभः, ज्योतिषपठनेन को लाभः, अपि च संस्कृतस्य वाङ्मयं कियद् विशालं वर्तते, सर्वेषां कल्याणाय कथं तत्र सूक्तयः वर्तन्ते, एतत् सर्वम् अधिकृत्य मया कवितायाः निर्माणं। वस्तुतः संस्कृतस्य प्रसारः व्यापकः स्यात्, तदर्थं संस्कृतकवितासु नाम किं विधं प्रणयनम् अतीव आवश्यकं भवद्दिशायां। मान्याः, अयं समीचीनः प्रश्नः अस्ति। यद्यपि संस्कृतस्य प्रकृतेः रक्षणाय प्रौढकाव्यानां निर्माणम् आवश्यकम्। प्रौढकाव्य निर्माणेन संस्कृतस्य प्रकृतेः रक्षणं भवति, परन्तु संस्कृतस्य सामान्य जनतासु प्रचाराय प्रसाराय सरला रसमयी लघु लघु शब्दान्विता पदान्विता कविता महती अनिवार्या वर्तते। कथं तत्सङ्गीतं झटिति एव आविश्वं प्रसरति, यद्गीतं सरसं भवति, सरलं भवति। अतः संस्कृतक्षेत्रेपि तादृशायाः रचनायाः नितान्तम् आवश्यकता वर्तते, यया रचनया सामान्यजनताः अपि संस्कृतं प्रति आकर्षिताः भवेयुः। एवमेव संस्कृतकविता लसिता संस्कृता स्यात् इत्येव वयं कामयमानः। दृश्याङ्कनकारेण नवीनकुमारेण सह अहं नारायणदत्तमिश्रः, DD न्यूज़ इत्येतदर्थम्। बर्मिंघम इत्यत्र भारतीय क्रिकेट दलेन 58 वर्षाणाम् अनन्तरं प्रथमः जयः आप्तः। तत्र भारतीयदलेन इंग्लैंड दलं 36 धावनाङ्कैः पराभूतम्। लॉर्ड्स इत्यत्र च जुलाई मासस्य 10 दिनाङ्कात् तृतीया निकषस्पर्धा भवेत्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।